रुचि तत् बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्डक्रियाधृक् दन्त्यास्यो यं हठाद्वः शमयतु दुरितं शक्तिजन्मा गणेशः। शिवं मणि आगतः प्रणम्यन्ति स्वामिचरणाः। अन्येषां कृते लिङ्क् प्रेषितं न वा? प्रेषितं स्वामिचरणाः। ओ नानुमानम् उतत्सत्तात् प्राणभृतश्च। यः अस्माभिः किम् अधीतं? भवता भवान् गृहे वर्तते यद्वा मार्गे क्वचित् मार्गे स्थितः? मार्गे अस्मि स्वामिचरणाः। अच्छा, मुक्तोपसृप्य व्यपदेशात् च अत्र उपसृप्य ये वायोः अपि आत्मशब्दवाच्यत्वे दोषः कः दोषः को दोषः इति शङ्कां निवारयति। मुक्तोपसृप्य व्यपदेशात् च वायोः यद्यपि वर्तते तैत्तिरीय उपनिषदि वर्तते नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि। तत्र वायोः प्रत्यक्षत्वम् और तस्यैव ब्रह्म ब्रह्म इति ब्रह्म वदिष्यामि। तद् ब्रह्म वदिष्यामि वायोः अपि यदि ब्रह्मबुद्ध्या उपासना क्रियते तत्र आत्मशब्दवाच्यत्वे न कोऽपि दोषः। किन्तु वायोपासना अर्थात् सूक्ष्मशरीराभिमानी सूत्रात्मनः लिंगशरीराभिमानी सूत्रात्मनः उपासनया मोक्षः न भवति। मुक्तोपसृप्य व्यपदेशात् च मुक्तैः और तत्र मुक्तैः और मुमुक्षुः इति उभयोः अत्र व्यपदेशः वर्तते। मुक्तोपसृप्य व्यपदेशात् किं भवति? वायुः न भवति। तत्तु वायुपासकानां प्राणोपासकानां मुमुक्षवः प्राणोपासनां न कुर्वन्ति। प्राणस्य प्राणः इत्यादिवत् पुरुषस्य ये उपासना क्रियते। वायुमेव प्रशंसन्ति इति ब्रह्माण्डछिद्रमार्गेण ब्रह्माण्डाभिमानिना प्रजापतिना इत्यादिभिः प्राणोपासकानां मुमुक्षुभिः उपास्यत्वं यद्वा तत्र अभ्युपगम्यत्वं न वर्तते। एतावता मुक्तोपसृप्य इत्यस्मिन् द्युभुवादि अधिकरणस्य द्वितीये सूत्रे मीमांसितम्। अनुमानगम्यं प्रधानमेव द्युभुवायतनं तस्य सर्वोपादानत्वात् इति न वाच्यं शब्दाद् आत्मशब्दात्। अतः शब्दः अपि वर्तते। अतः शब्दः को वर्तते? अतः शब्दोपदेशात्। आत्मशब्दो ये रूढ़िया चेतनम अविदधानो उपकरणी भाव संबंध एव प्रसिद्धो नाश्रयाश्रयी भाव आत्मशब्दस्य। यह तो आश्रयाश्रयी भाव इव प्रतीतेः द्यो पृथिव्यन्तरिक्षैः आश्रयाश्रयी भाववाचके नैव उद्योत शब्दः उपात्तत्वात् उत शब्देन उपात्तत्वात्। अतः शब्दात् आत्मशब्दात्। अतः इत्यनेन आत्मशब्द एव अत्र विवक्षितम्। अस्य शिवार्गमुनिदीपिका पठ्यते। अच्छा, अग्रे भी वर्तते कथमेतद् वायोः संभवति। अतः शब्देन वायोः सर्वोपादानत्वं न संभवति। यद्यपि तत्र सर्वोपादानत्वं वायोः उक्तं कस्मिंश्चित् कारिकादिषु सर्वं जनयति प्राणः चेतोंशोऽनु पुरुषः पृथक् इति रीत्या तत्र उक्तमेव।
किन्तु तत्र प्राण इति अत एव प्राण इति ब्रह्मणः एव तत्र व्यपदेशः वर्तते। वायुवात्मकेन प्राणेन वायुवात्मकस्य प्राणस्य तत् उपादानत्वं सर्व उपादानत्वं न भवति। परमेश्वरात्मक एव वायुः सूत्रात्मा परमेश्वरात्मक एव पारमेश्वरीषु अष्टासु मूर्तिषु एकत्वात् ततो न वायुरिति निर्णयः। यद्यपि पारमेश्वरात्मक एव वायुः भवः शरवः रुद्रः ईशानः भवश्च रुद्रो पशुपतिः भवः शरवः रुद्रः पशुपतिः ईशानः कति सन्ति मूर्तयः अष्टौ। अष्टमूर्तिषु भवः शरवो रुद्रः इति भवति पाशु तत्र वायुमूर्तिः। वायुव्यात्मकत्वात् मूर्तेः तत्र तस्यापि वायुमूर्तेरपि परमेश्वरात्मकत्वात् सर्वोपादानत्वं स्यात् चेत् का हानिः? प्रलम्बन्ते तो अंके हाँ जी, नारायण परमेश्वरात्मक एव वायुः सूत्रात्मा पारमेश्वरीषु अष्टासु मूर्तिषु एकत्वात् तस्य पूर्वम् अष्टमूर्त्याधिकरणे सम्यक् निर्णयः जातः। ततो न वायुः इति निर्णयः। यदि वायुः त्वन्येषां सप्तमूर्तीनां का गतिः स्यात्? क्यों जी? शिवं मणि जी, जी स्वामित्रण इदानीं नैकेषु सर्वोपादानत्वे सति कस्यचित् एकस्य उपादानत्वम् उक्ते तु तत्र अन्येषां व्यावर्तनं न शक्यते। तथैव अष्टमूर्तिषु यत् केवलं वायुमूर्तेः एव परमेश्वरात्मकत्वम् इति कृत्वा तस्यैव सर्वोपादानत्वं कश्चित् मन्येत चेत् तत्तु समीचीनं न स्यात्। कथम्? जी स्वामित्रण सर्व प्रसिद्ध सर्वैः अप्रसिद्ध सर्वेतर ज्ञेयान्तर्विमोकपूर्वकं सर्वं इतरज्ञेयस्य विमोकपूर्वकं ज्ञेयत्वव्यपदेशात् तत्र नानुध्यायान् इति वचोभिः वायोः सर्वात्मकत्वं निषिध्यते। वायोः सर्वात्मकत्वं तु नास्ति एव। वायोः स्वयं सृष्ट्यन्तरभावात् वायुआत्मकस्य वायुतत्वावच्छिन्नस्य परमेश्वरस्य सर्वोपादानत्वं न संभवति। अत एव किमुक्तम्? सर्वेतर ज्ञेयान्तर्विमोकपूर्वकं यत्किमपि ज्ञेयव्यतिरिक्तं परमेश्वरव्यतिरिक्त ज्ञेयस्य व्यावर्तिते सति व्यावर्धनपूर्वकं तस्यावशेषित्वेन यः अवशिष्टः स भवति तस्यैव ज्ञेयत्वव्यपदेशात् नानुध्यायान् बहून् शब्दान् वाचो विग्लापनगुं हि तद् विग्लपनगुं हि तत् इति प्रसिद्ध वागन्तर्विमोकपूर्वक ज्ञेयत्वव्यपदेशाच्च अयं द्युभुवाद्याधारः परमेश्वरे अवसीयते। तत्र किम् द्युभुवाद्याधारत्वं परमेश्वरे अवसीयते। अतः इतरेषाम् अन्यमूर्तीनां परमेश्वरमूर्तीनां न भवति सर्व किम् सर्वोपादानत्वम्। और तत्र एकस्य वायुमूर्तेः अपि तस्मिन्नेव अन्तर्भावात् वायुमूर्तेरपि सर्वोपादानत्वं न भवति। अतएव अन्येषां वार्ता अष्टमूर्ति इत्यादीन् व्यावृत्य यस्य मूर्तयः सन्ति पृथिव्या वायुआदीनां तस्य सर्वोपादानत्वम् इति यावत् राद्धान्तितम्। आधारत्वं वायुर्न संभवति इत्याह कथमिति अयमिति पदाद विशेषणत्वेन प्रतीतं द्युभुवादाधारत्वम् एतत्पदेन परामृश्यते। ननु वायुर्वै गौतम तत्सूत्रम् इत्यादि श्रुत्यन्तरे वायोः तत्प्रसिद्धम् इत्यत आह परमेश्वरात्मक इति। पारमेश्वरमेव द्युभुवाद्यायत आधारत्वं तन्मूर्तिभूते वायुवौ व्यपदिष्टं तत्र इति भावः।
ननु इत्यनेन पूर्वपक्षः अत्र प्रत्यवस्थितः वायुर्वै गौतम तत्सूत्रम् एवं वायोरेव परमेश्वरात्मकत्वम् अत्र स्थापितं द्युह्वाधारत्वे और अतएव तलवकारिणाम् उपनिषदि परमेश्वर बलायत्तेन दैत्य विजयेन तृप्तान् देवान् दर्पापनोदनेन अनुग्रहीतम् तेषां दृष्टिगोचरे यक्षरूपेण प्रादुर्भूते परमेश्वरे का एषा इति जिज्ञासयाः देवैः तत्समीपं प्रेषितो वायुः वायुर्देवानां चेपिष्टः देवता इत्यपि वर्तते ऋग्वेदे वायुः तस्य पुरतः तेन यक्षेण तृणं स्थापितं त्वयि किं वीर्यम् इति पृष्टे सति वायुः कथयति अहं किं शोषयामि यदिदं किञ्च तेन तृणम् अपि शोषितुं न शकितं वायुना अत एव स तु नैतद् अशकत् विज्ञातुं किमेतद् यक्षमिति यक्षरूपेण प्रादुर्भूते परमेश्वरे का एषा इति जिज्ञासाया देवैः तत्समीपं प्रेषितो वायु ये कमपि इदानीम् अवहेलयति क एषः कः भवान् कः भवति अस्मदादीनां पुरतः तो एवं परमेश्वरे क एषा इति जिज्ञासया देवैः तत्समीपं प्रेषितो वायुः कस्त्वं तव किं बलम् इति पृष्टो वायुरहं मम त्रैलोक्यमपि चालयितुं बलम् अस्ति इत्युक्ते देवी भागवतस्य उपाख्याने तत्र भवति एवं और अस्माकम् उपाख्याने केनोपनिषत् इत्यादिषु तु केनोपनिषत् इत्यस्य एव Solamente Sandro, no una band. इदानीं स्वामी पादानां ध्वनिः न आयाति स्वामी इदानीं जी इदानीं श्रूयते स्वामी Solamente solamente नारायण ये केनोपनिषत् आख्यानं देवी भागवते उपबृंहितम् इतिहासपुराणाभ्यां किं वर्तते वेदार्थम् उपबृंहयेत् वेदम् उपबृंहयेत् वेदार्थं वा उपबृंहयेत् वेदार्थमुपब्रह्मयेत् वेदार्थम् विभेदात् वेदो मामयं प्रहरिष्यते विभेत्यल्पश्रुतात् वेदो यदयं मां प्रहरिष्यति इतिहासपुराणाभ्यां वेदार्थम् उपबृंहयते अतीव अमोघा युक्तिः वर्तते वेद प्रामाण्ये पुराणे इतिहास समन्वये ये वज्रोपमा युक्तिः वर्तते जी स्वामी अत्र अल्पश्रुतात् वेदः अल्पश्रुतात् नाम इतिहासपुराणादिषु अकृतभूरिपरिश्रमात् तत्र इतिहासपुराणादिभ्यः वेदार्थस्य उपब्रह्मणे असमर्थः पदवाक्यमात्रं निघण्टुनिरुक्तरीत्या एव वेदार्थं यः परिकल्पते
तं वेदः स्वयं विद्यते यदयं मां प्रहरिष्यते। तत्र केनोपनिषद्वाक्यं तत्र यक्षोपाख्यानम् अस्य कृते ये पौराणिकम् उपाख्यानम् अत्र दत्तं ब्रह्मदेवेभ्यो विजिज्ञा इत्यादि खण्डे। तस्माद् द्युवादनेन ये किं तव किं बलम् इति तेन पृष्टो वायु अहं मम त्रैलोक्यम् अपि चालयितुं बलमस्ति इति उक्त्वा तेन इदं चालय इति पुरतः तृणं निधाय सर्वेणापि प्रयत्नेन तृणमपि चालयितुं न शकितं तेन वायुना। श्रूयते ब्रह्मदेवेभ्यो विजिज्ञा इत्यादि खण्डे। तस्माद् द्यौ भुवाधारो न वायुः इति उपसंहरति तत इति। अत्र एवं शङ्का भवति वायुः अत्र अपेक्षते सर्वाधारत्वेन यद्वा सर्वोपादानत्वेन प्राणः वा वायुवात्मकः प्राणश्च वायुवात्मकः एव वायुः वा प्राणः वा प्राण इति पक्षे तत्र अस्माकं भाष्यकारैः तत्र केनोपनिषद्भाष्ये प्रोक्तम् आत्मयाजी तु संस्कुरुते अनेन मे प्राणाः आत्मयाजी तु कुरुते अनेन मे प्राणाः संस्क्रियेदिति। प्राणस्यापि सर्वात्मकत्वात् प्राणस्यापि सर्वोपादानत्वं तत् भङ्ग्या समर्थितं वर्तते। किन्तु वायु पंचभूतान्तरवर्ती चतुर्थं महाभूतं वायोः सर्वोपादानत्वं तो कथमपि न सिद्ध्यति। शोभनम्। जी स्वामी शरण। अच्छा, तो महाभूतयं वायोः सर्वाधारत्वं सर्वोपादानत्वं महाभूतानि तु प्रधानं तु वर्तते। प्रधानस्य सर्वोपादानत्वं स्यात्। ये प्रधानम् अत्र अनुमानं प्रत्यक्षानुमानाभ्यां प्रत्यक्षा श्रुतिः अनुमानं स्मृति स्मृत्यादिभ्यः सांख्यादिशास्त्रेभ्यः आनुमानिकं किं भवति महत्तत्वं प्रधानतत्वं तु किं सर्वोपादानं प्रधानतत्वस्य सर्वोपादानत्वे तु न कापि बाधा। तथा हि यस्मिन् द्यौरित्यादि मन्त्रे द्युभुवाधारत्वस्य अनुवादेन अपेक्षिता प्राप्तिरानुमानिकी ग्राह्या। आनुमानिकी ग्राह्या तत्र अनुमानम् इति आनुमानिकी ही प्राप्तिः श्रौत प्राप्तेः शीघ्रतरः। अनुमानस्य प्रत्यक्षम तत्र यद्यपि सिद्धान्ततः अनुमानं भवति स्मृतिरेव, किन्तु अनुमानं श्रौत तत्र श्रोत्रियाणां न ये अनुमानं भवति प्रत्यक्ष अनुमानस्य सामग्रीत्वेन वैदिकमन्त्राणाम् एव तत्र भवति। वैदिकमन्त्रेभ्यः यद् प्रतिपादितं तद् भवति सामग्री। ये अस्माकं मदे एव अनुमानं भवति स्मृतिः। अत्र तु अनुमानं पञ्चविधं तत्र प्रत्यक्षानुमान इत्यादि येषु प्रमाणेषु अन्यतमः द्वितीयः प्रमाणं भवति अनुमानः। अनुमानतः श्रुतितः श्रौतलिङ्गस्यैव विलम्बित प्रवृत्तिकत्वात् अनुमानस्य प्रत्यक्षमात्रापेक्षा श्रुतेर्व्युत्पत्ति ग्रहादौ उभयापेक्षा इति अनुमानतः श्रुतितः श्रौतलिङ्गस्य एव विलम्बित प्रवृत्तिकत्वात्। तो अनुमानेन झटिति भवति इति अनुमानेन शीघ्रमेव तस्य प्रधानस्यैव किं सर्वोपादानत्वं सिद्ध्यति, न तु श्रुत्यन्तरलब्धा। आनुमानिकी द्युभुवाधारत्वस्य अनुवादेन अपेक्षिता प्राप्तिः आनुमानिकी ग्रह्या। अत्र श्रुत्यन्तरलब्धा या श्रुतिः तत्र पूर्वतरा श्रुतिः अन्यत् श्रुतिवाक्यम् अन्यत् प्राप्तं श्रुतिवाक्यं प्राक्तनस्य उपोद्बलकत्वेन उदाहर्तुं शक्यं, किन्तु तेन किं भविष्यति आनुमानिकी ही प्राप्ति श्रौतप्राप्तेः शीघ्रतरः। पुरा श्रुतिवाक्यं तस्य
तस्य श्रुतिवाक्यस्य उपोद्बलकत्वेन अवान्तरश्रुतिः यदानीं परिकल्प्यते यद्वा अनूद्यते तस्मिन् कश्चित् विलम्बः भवति। आनुमानिकी हि प्राप्तिः श्रौतप्राप्तिः शीघ्रतरः। यदि अनुमानेनैव प्रधानस्य महत्तत्वस्य यद्वा प्रधानस्य जगत्कारणत्वं यद्वा सर्वोधारत्वं सिद्ध्यति तर्हि अनुमानस्य एव तावत् तत्र लाघवं स्यात्। अनुमानस्य प्रत्यक्षमात्रापेक्षा श्रुतेर्व्युत्पत्तिग्रहात् गृह्यादौ उभयापेक्षा इति अनुमानतः श्रुतेः श्रुतितः श्रौतलिङ्गस्य एव विलम्बितप्रवृत्तिकत्वात्। यदि श्रुतितः श्रौतलिङ्गस्यैव अनुमानं क्रियेत चेत् तत्र तस्य समर्थनं स्यात् चेत् तो तत्र प्रवृत्तिः विलम्बिता स्यात्। किन्तु यत्र अनुमानस्य प्रत्यक्षमात्रापेक्षा अनुमानस्य प्रत्यक्षे तु भवति न कश्चिदपि व्यवधानम्। अनुमाने प्रत्यक्षमात्राम् अपेक्ष्य श्रुतेर्व्युत्पत्तिग्रहात् उभयापेक्षा इति अनुमानस्य झटिति भवति। श्रौतलिङ्गम् अपेक्षा श्रुतितः श्रौतलिङ्गस्य यदानीं प्रवृत्तिकं भवति विलम्बितप्रवृत्तिकत्वात् प्रवृत्तिकम् अपेक्ष्य अनुमानेन तत्र आनुमानिकी प्राप्तिः क्षिप्रतरा भवति। तत् कथम् एतत् ततश्च सर्वोपादानतया विभुवादानत्वेन अनुमानगम्यं प्रधानम् एव। तत्र अस्मिन् पक्षे अनुमानस्य सामग्री अपि श्रुतिवाक्येभ्यः एव भविष्यति। यतो स्वतः एव अनुमानान्तरस्य सामग्री भवितुं न शक्नोति। प्रत्यक्षस्य तत्र प्रवेशः नास्ति। द्युभुवाद्यायतने तत्र आयतनत्वं वायोः द्युभुवादि आयतनत्वं सर्वाधारत्वं यद्वा वायोः एव सर्वोपादानत्वं तत्र प्रत्यक्षविषयः तु नास्ति। तत्र प्रधानम् एव यस्मिन् द्यौरित्यादिना अनुद्यत इति मन्त्रोपक्रमस्य तावत् प्रधान एव स्वारस्य प्रधाने एव स्वारस्यम् अवगम्यते। तथा उपसंहारिकस्य सेतुशब्दस्य अपि एष सेतुः विधरणम् इत्यस्मिन् वाक्ये उपसंहारिकस्य सेतुशब्दस्य अपि किं भवति स्वारस्यम् अवगम्यते। स हि शीञबन्धन इति धातोर्व्युत्पन्नो बन्धनहेतुम् आचक्षते। अत्र सेतुर्विधरणम् शीञबन्धने इत्यनेन बन्धनहेतुम् आचष्टे न च बन्धनहेतुमात्रं जलबन्धनहेतुमात्रं वा तदर्थः। न च बन्धनहेतुमात्रं जलबन्धनहेतुमात्रं वा तदर्थः। घटोदर निस्सरन् जलबन्धनहेतु मधुच्छिष्टादैरपि आमघटे ये घटे कश्चित् छिद्रे सति तत्र मधुच्छिष्टं भवति। मोम् इति पदवाच्यं मधुच्छिष्टं भवति। ये मधुच्छिष्टं यस्य ये चर्मगारादयः येन तस्य सूत्रं दृढीकुर्वन्ति तो तत् नियुज्य छिद्राणि अवरुध्यन्ते। मधुच्छिष्टं मोम् इति पदवाच्यं मधुच्छिष्टादैरपि तदर्थत्वप्रसङ्गात्। बन्धनहेतुमात्रं जलबन्धनहेतुमात्रं वा तदर्थः। शीञबन्धन तत्र एष सेतुः विधरणं तत्र सेतु इति पदस्य शीञबन्धने ये भवता कदाचित् ज्ञातं स्यात् द्वितीयमावाग जी बंधने शिनोति स्वांतरम। सेतुः हाँ जी सेतुबन्धः सेतु इति बन्धनार्थ धातुः वर्तते। क्वचित् सेतुबन्धः इति उभयोरपि बन्धनार्थ पदयोः क्वचित् उभयोः अपि तत्र प्रयोगः दृश्यते। शीञबन्धने इति धातोर्व्युत्पन्नो बन्धनहेतुम् आचष्टे सेतुः सेतुबन्धः। तत्र सेतुः अपि यदि बन्धनार्थम् और सेतुबन्धः इति तत्र तु तत्र किं स्यात् तत्र
व्याकरणदिशा अशुद्धं स्यात् सेतुबन्ध इति। जी जी संपदा अथवा यद् हेतु प्रतिबद्ध सत्यं संपदा सुदु सेतु सेतु इत्येव पर्याप्तं संपदा तदा बन्ध इति निर्माणम् इति संपदा तदेव अग्रे वक्ष्यति। यदि बन्ध श्रियबन्धन इत्यनेनैव सेतुः निष्पद्यते जी तर्हि व्युत्पन्नो बन्धहेतुम् आचष्टे न च बन्धनहेतुमात्रं जलबन्धनहेतुं वा तदर्थः। जलबन्धनं तत्र आमगतछिद्रयुक्तघटानां जलबन्धनं मधुच्छिष्ट इत्यादि प्रदानेन तत्र तस्य विवरादीनां रोधः क्रियते, तस्यापि नाम सेतुः कथं न स्यात्। तदर्थत्व प्रसंगात् किंतु पारावार मध्यवर्तित्य विशेषितो जलबंधन हेतुस्तदर्थ इति अभ्युपगन्तव्यम्। तस्मादिह लक्षकेन सेतुशब्देन पारावत्वम् एव लक्षयितुम् उचितम्। सेतुः नाम पारवत्वम्, पारवत्वं न तु बन्धनार्थ धातु। तो बन्धनमपि समीचीनम्। उभयोः तटयोः रज्ज्वादिना आदौ बन्धनादिकं कृत्वा सेतुः निर्मीयते। एष सेतुः विधरणम् इत्यस्मिन् सेतुपदस्य बन्धनार्थं बन्धनार्थः बन्धनार्थे उपयोगः अपि समीचीनम्। सहजत्वात् शब्दार्थैक देशत्वात् च न तु प्रापकम्। यः सेतुरीजानानां तत्र ईजानानां सेतुः अत्र यापि किं बन्धनार्थम् एव वर्तते कठोपनिषदि। ईजानानाम् ईजानाः यज्ञादिषु निरतानां यः सेतुः अत्र प्रापकत्वं पारवत्वं तु अत्र सेतु इत्यस्य मुख्यः अर्थः। तस्मादिह लक्षिकेन लाक्षणिको अर्थः सेतुशब्दस्य पारवत्वम् एव लक्षयितुम् उचितम्। सहजत्वात् शब्दादैः शब्दार्थैकदेशत्वात् च न तु प्रापकत्वम्। कादाचितकत्वात् शब्दार्थ बहिर्भूतत्वात् च। वद्रानेन एवं युक्तिः दीयते यत् सेतु इत्यस्य सेतुशब्देन पारवत्वं लक्षयितुम् उचितं। सहजत्वात् तत्र सहजो अर्थः कदाचित् पारवत्वं भवति सेतु इत्यनेन ये किं भवति तत् तत्र नद्यादीनां पारङ्गमने हेतुत्वात् सेतु इत्यस्य पारावत्वम् एव मुख्यो अर्थः। प्रापकत्वं कदाचित्कत्वात् शब्दार्थ बहिर्भूतत्वात् च। सहजत्वात् सहजत्वात् शब्दार्थैकदेशत्वात् च न तु प्रापकत्वं प्रापकत्वं कादाचित्कत्वात् शब्दार्थ बहिर्भूतत्वात् च। पारवत्वं तु प्रधानस्य एव अस्ति न ब्रह्मणः। पारवत्वं प्रधानस्य एव ब्रह्मणः पारवत्वं न भवति। अत्र प्रधानस्यैव अस्ति। यत् प्रधानं नाम कार्यब्रह्म इति दृष्ट्या कार्यब्रह्मण एव पारवत्वम्। ननु पारवत्वलक्षणायाम् अमृतस्य सेतुः इति कथनम् अन्वेति। एष सेतुः विधरणम् अमृतस्य सेतुः अमृतस्य सेतुः इति कथनं पारावत्वलक्षणायां तत्र कथम् अन्वेति इति पूर्वपक्षः। न खलु अमृतस्य सेतुरित्यन्वयो अभ्युपगम्यते किन्तु अमृतस्य एष सेतुः। तो अमृतस्य सेतुः इत्यन्वयः अत्र नाभ्युपगम्यते किन्तु अमृतस्य एष सेतुः। अमृतस्य एष सेतुः इत्यनयोः बहुभेदः वर्तते। क्यों जी शिवम मणि जी? जी संत आचार्य चरण कमले दियो नमो नमः। नारायण नारायण नारायण। आत्मशब्दो एवं च उपक्रमोपसंहारानुसारेण प्रतरदनाधिकरणनयात् मध्यपातिनी आत्मश्रुतिः अन्यावाचो विमुञ्चत।
अन्यावाचो मुञ्चत वाचां विगलपनगंहितत् इति युक्तिश्च नैतप्या कथम् आत्मशब्दो देहपरः। इदानीं ह्यः अस्माभिः विचारितम् आसीत् आत्मा जीवी धृतौ देह अविधानकोशे आत्मशब्दस्य जीवः धृतौ देह इत्यपि। अहं प्रतीतिरप्येषा शरीराद्यवसायिनी किं वर्तते तत्र प्रतिभिज्ञाकारिकायां शिवं मणिजी शरीराद्य व्यवसायी एवं स्वानी। शरीराद्यवसायिनी तो तत्र शरीराद्यवसायित्वात् आत्मशब्दः शरीरेऽपि रूढि देहेऽपि रूढि। एवं च द्युभुवालयायतनं द्युभुवार्यायतनं प्रधानम् एकमेव युष्माकं देहं जानी ध्रुवं स्थूलशरीररूपदेहान्तर्विषया देहत्ववाचो विमुञ्चथा। देहत्ववाचो देहातादात्म्य प्रसक्तवाचः विमुञ्चथा। तर्हि एव ये शिष्टाचारस्य वर्तते ये प्रायशः अद्वैतिषु अद्वैतिनामेव शिष्टाचारः अयं शरीरं भवतां ये देहः इदं शरीरम् इदं शरीरं क्वचित् ये पाञ्चालेषु उत्पन्नः एवं अद्वैतवादिषु नियमः वर्तते। साक्षात् अहं शरीरः अहं तत्र उत्पन्नः इति न कथयन्ति। देहस्तु न स्थूलो विवक्षितः। देह इति पदेन इदानीं यद्यपि आत्मा इति देहे रूढिः अभिधानकोशे तत्रस्य ये किं वर्तते देहपर्यायत्वेन अपि आत्मशब्दः देहपर्यायत्वेन अपि स्वीक्रियते। तथापि देह इत्यनेन केवलं स्थूलशरीर एव न विवक्षितः अपि तु स्थूलसूक्ष्मकारणेषु शरीरत्रयेषु आगमापायिनः ततो विवेकस्य सुज्ञानत्वात्। किन्तु अव्याकृत देह सूक्ष्मो विवक्षितः। अत्र सूक्ष्म देह अव्याकृत सूक्ष्मदेहे किं भवति ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि मनोबुद्धि पंचप्राणाः आहत्य सप्तदशकं भौतिकं लिंगं सूक्ष्मशरीरं भवति। तो अव्याकृत देहः सूक्ष्मो विवक्षितः। यदनुबन्धनात् बन्धनादि अयं संसारः प्रवर्तत तस्मात् प्रधानं द्विभुवा आधार इति युक्तं। जीवो वा स्यात् मनःप्राणसम्बन्धाश्रयणात् न च जीवस्य मनःप्राण उपकरणो एवं तदगतभेदप्रतियोगित्वेन जीवोऽपि निर्दिष्ट एव। अतः स्वतः परमेश्वर एव द्युभुवादि व्यापारः आधारः। तो एतावता पूर्वपक्षः उपस्थापितः। ततो न वायुरिति निर्णयः भंग्या सर्वेषामपि व्यावर्तनं जातम् और तत्र परमेश्वरस्यैव सर्वाधारत्वम् और सर्वोपादानत्वम् इति यावत् ये सिद्धान्तितं प्रकरणात्। अतः स्वतः परमेश्वर एव द्विभुवाद्याकारः। यदा लोके दृश्यते कि सैनिकेः यदा सेनापतिः युद्धे परास्तः तो राजा परास्तः राजा विजितः इत्यादि लोकव्यवहारः वर्तते। सेनापतिः परास्तः सेनापतिः विजिता इति न कोऽपि ब्रूते। तद्वदिहापि परमेश्वर एव द्युभुवाध्यात आधारः और महदादिभ्यः महदादिद्वारेण द्युभुवाधारत्वं परमेश्वरस्य इति शंका स्यात् चेत् तस्य समाधानाय पंचमं सूत्रं प्रवृत्तं प्रकरणात्। एवं तदगत भेद प्रतियोगित्वेन जीवोऽपि निर्दिष्ट एव। एवं उभयोर निर्दिष्टत्वाविशेषे परमेश्वर एव द्युभुवादि आधार इत्यत्र किं विनिगमकम्। परमेश्वरस्य एव द्युभुवाधारत्व आधारत्वे विनिगमकं किं तमेवैकं विजानद। जुष्टं यदा पश्यति रुक्मवर्णम् इत्युभयत्रापि ज्ञेयतया निर्दिष्टत्वं विनिगमकम्। वादी अत्र पूर्वपक्षः पृच्छति परमेश्वरस्य द्विभुवाधारत्व इत्यत्र विनिगमकं किम् उच्यते। इदानीम् उत्तरपक्षेण प्रोक्तं तमेवैकं जानतः जुष्टं यदा पश्यति उक्तमरणम् इति उभयत्रापि ज्ञेयतया निर्दिष्टत्वं विनिगमकम्। सिद्धान्तिना तन्निराक्रियते चेत् न शरं उपासा निशितं सन्दधीत तद्विज्ञानेन परिपश्यन्ति धीराः। ये उपासा निशितं
ये श्रीमद्भागवते भी वर्तते। ये को वर्तते इति इदानीं न स्फुरति। 11 स्कन्धे बुद्ध्या उपासा निशितया शरं ह्युपासा निशितं सन्दधीत तद्विज्ञानेन परिपश्यन्ति धीरा ईशोऽनुरात्मा चेतसभ्येदितभ्यः इति पूर्वमन्त्रेषु जीवस्यापि ज्ञेयतया निर्देशदर्शनात् इत्याशङ्क्य आह स्वतः परमेश्वर इति। तत्र जुष्टं यदा पश्यति ये अस्य द्युवाधारत्वं परमेश्वरस्य अस्य विनिगमकं किं तमैवैकं जानथ इत्यादि श्रुतयः। पूर्वश्रुतिः तमैवैकं जानथ इत्यस्मिन् किं वर्तते? पूर्वापरमन्त्रेषु जीवस्यापि ज्ञेयतया तमैवैकं जानथ, अत्र जीवस्यापि ज्ञेयत्वं। जुष्टं यदा पश्यति रुग्मवर्णं तत्र अपरमन्त्रेषु अपि जीवस्यापि ज्ञेयतया निर्देशः वर्तते। निर्देशनिर्दर्शनात् आशङ्क्य आह स्वतः परमेश्वरः। तत्र जीव महत् प्राण इत्यादीनि व्यावृत्य स्वतः परमेश्वर एव किं भवति? द्युभोधारत्वं, परमेश्वरस्य सर्वाधारत्वं और सर्वाधारत्वं अपरं किमासीत्? सर्वोपादानत्वं च। अयमाशयः समाने वृक्ष इति मन्त्रे ईश शब्देन प्रकरणोपदात् प्रकरण उपपदादि संकोचकरहितेन स्वतः सिद्ध निरतिशय ऐश्वर्यशाली परमेश्वरो निर्दिष्टः। तत् कीदृशः परमेश्वरः? ईश इति शब्देन ये समाने वृक्षे परिशस्व जाते अत्र तयोरन्यः पिप्पलं स्वादु अस्ति अनष्टन्यन्योऽभिचाकशीति। अनीशया शोचति मुह्यमानः। तत्र अनीशया अर्थात ईश्वर भाव व्यतिरिक्तः जीव भावेन और अनीशया शोचति मुह्यमानः भवति। अनीशः अनीशया ईश्वर ऐश्वर्यरहितः जीवः मुह्यमानः शोचति। प्रकरणोपपदादिसंकोचरहितेन स्वतः सिद्धनिरतिशयैश्वर्यशाली परमेश्वरो निर्दिष्टः, न तु जीव। जीवस्तु तत्प्रसाद आधेय सत्य संकल्पत्वादि तदैश्वर्यैक देशशाली। जीवे संसर्गाध्यासेन परमेश्वर गुणानामपि कदाचित् ये स्फटिकमणिवत्, तत्र स्फटिकमणि तु न भवति, ये किं भवति? जपाकुसुम संसर्गाध्यासेन तत्प्रसादाधेय ईश्वर प्रसादेन सत्यसंकल्पत्वादि तदैश्वर्यैक देशशालित्वं जीवेपि कदाचित् वर्तते। किंतु साक्षात् भुवादि आधारत्वं और सर्वोपादानत्वं जीवे तत्कथमपि भवितुं न शक्नोति। तत्रापि ये भवति तत्प्रसादाधेय ईश्वर प्रसादाद् विश्वामित्रादीनां स्वर्गादि नूतन स्वर्गादि परे तत्र निर्माण सामर्थ्यं प्रसिद्धं पुराणादिषु। तो तत्र ऐश्वर्य एकदेशशालित्वम् एव भवति। नहि यत्र नाकाधिपत्यं यत्र वस्तुतः स्वर्गवास्तविकस्य स्वर्गस्य अपि संकल्पफलेन निर्मातृत्वं विश्वामित्रादीनां सिद्ध्यति। कथं? किं शिवमणि जी? जी स्वामिचरण। यत्र शङ्कोः कृते विश्वामित्रेण मुनिना यत् नूतनं स्वर्गः परिकल्पितं तद्वत् किं सम्पूर्णं द्युभुवादीनपि कल्पयितुं सामर्थ्यं तस्य भवितुं शक्नोति किम्? क्वचित् तु न प्रसिद्धं जी शक्नोति। तर्हि प्रोक्तं सत्यसंकल्पत्वादि तदैश्वर्य एकदेशशाली। एवं रूपात् भेदव्यपदेशात् परमेश्वर एव द्युभुवाध्याधारः इति युक्तम्। तत्र आधाराधेयत्वं परमेश्वरस्य एव आधारत्वम् एवं इति युक्तम्। अनादिसिद्ध परमेश्वर्यस्य एव अनादिसिद्ध द्युवाधारत्व उपाधिकत्वात्। इदानीं कदाचित् एवं शङ्का स्यात् कदानीं परमेश्वरस्य द्विभुवादीनाम् आधारकत्वं कदानीम् आरब्धम्? अनादित्वात्।
न हि सृष्टेः पूर्वं तस्य आधारत्वं भवति प्रलयात्ते तद् न भवति तत्र किं ध्वांशवान् देवदत्त भवन् देवदत्त गृहम् इत्यादिवत् द्युह्वादि आधारत्वेन परमेश्वरस्य स्वरूपलक्षणा वा तटस्थलक्षणा वा न निर्णीयते अनादिसिद्ध परमेश्वरस्यैव परमेश्वरस्य ऐश्वर्यम् अनादिसिद्धम् अनादिसिद्ध द्युह्वाधारत्व उपाधिकत्वात् अनादिसिद्ध द्युह्वादि आधारत्वम् अपि अनादिसिद्धम् यथा यथा परमेश्वरस्य ऐश्वर्यम् अनादिसिद्धम् तथैव द्युह्वादाधारत्वम् अपि अनादिसिद्धम् ननु यस्मिन् द्यौरित्येतन मंत्र समनन्तरामनाते यस्मिन् द्यौज पृथ्वी च प्रतिष्ठिता इति वा मन्त्रः अरा इव रथनाभौ संगृता यत्र नाड्यः स येषोऽन्तश्चरते बहुधा जायमानो अस्मिन् मन्त्रे प्रकृतं द्विभुवाद्याधारममात्मानं स एष इति परामर्शते उपरि प्रोक्तम् एतद् अमृतं न स एष अमृतम् इति प्रोक्तं तो सा एष इति परामृश्य तस्य हृदयान्तःसञ्चरणम् उच्यते तथा हि अरनाभिन्यायेन यत्र नाडीनां संहतत्वं प्रत्यन्तरप्रसिद्धं तत्र इति अनुज्ञते नाडीनाम् अरणाभिन्यायेन यथा सर्वेपि चक्र अन्तर्वर्ति चक्रधारणाय अरा स्पोक् इति नामधेया भवन्ति तो तेषां एक्सिल् इत्यस्मिन् सर्वेषाम् अन्तर्भावः भवति तदैव द्वासप्तति नाडीनां चतुर्दश नाडीनां त्रयेषु और त्रयाणां भवति एकस्मिन् सुषुम्नां मध्यनाट्यां समावेशः अस्य भवति अरनाभिन्यायः अस्य नाम भवति अरनाभिन्यायः अरनाभिन्यायेन यत्र नाडीनां संहतत्वं श्रुत्यन्तरप्रसिद्धं तत्र इति अनुद्यते प्रसिद्धं श्रुत्यन्तरेषु हिरिता नाम हृदयस्य नाड्यो द्वासप्ततिः अत्र हिरिता इति पाठभेदः वाजसनीये हिता नाम इति नाडी भवति हिता नाम हृदयस्य नाड्यो द्वासप्ततिः सहस्राणि हृदयात् पुरीततम् इति अभिप्रतिष्ठन्त इत्यादिषु हृदय ईश तत् एष इति पदेन एषः हृदयम् शिवस्य लीलामंगल विग्रहेण कैलासादिशि प्रसिद्धोऽपि संचारो हृदये न प्रसिद्धः एत्र भवति योगिनाम् एव दृष्टिर्निर्भ्रान्ता भवति शास्त्रवचोभिः योगिभिः नाडी अरनाभिन्यायेन सुषुम्नान्तरवर्ति समेषां नाडीनां तत्तद्विषयेभ्यः परावृत्य एकस्यामेव नाड्यां यदानीं समावेशः भवति तत्र भवति किम् तत्र भवति हिरितानां हृदयस्य नाड्यो हृदाय प्रसिद्धं तु श्रुत्यन्तरेषु हिरितानां हृदयस्य नाड्यो द्वासप्ततिः तु परब्रह्मणः एवं हृदयस्य अन्तःसरन् सञ्चरति इति नति येष इति पदे अस्य पदं बहु रहस्यगृहीतं वर्तते एषः स य एषोऽन्तरादित्ये पुरुषः स य एष आत्मा तत्र एष इति पदेन एष आत्मा एष अमृतं ततो एष इति पदम् उच्यते परब्रह्मणः शिवस्य लीलामङ्गलविग्रहेण लीलामङ्गलं तत्र शिवयोः विहारस्थाने कैलासादिषु प्रसिद्धोऽपि सञ्चारो हृदये न प्रसिद्धः तस्यापि नाम हृदयं न भवति तस्यापि इदन्तया एव तस्य धीयत्वं भवति प्रमेयकूटौ प्रवेशात् तच्च हृदयं न भवति किन्तु अन्तर्यामितया तत्र अवस्थानमात्रं प्रसिद्धं कैलासादिषु य आत्मनि तिष्ठन् इत्यादिषु श्रुतिषु आत्मनि तिष्ठन् यः आत्मानं वेद यमात्मा न वेद इत्यादि श्रुतिषु अत एव सूत्रकारोऽपि स्थानादि व्यपदेशाच्च अस्मिन् सूत्रे तत्र हृदय दक्षिणे कंठे और हृदयाकाशे मूर्धनि इति स्थानादि व्यपदेशात् अवस्थिते इति काशकृत्स्नः इति अन्तर्यामितया तत्र अवस्थानमात्रेण व्यवहरति न तु सञ्चारम्
तो तस्माद् अशक्य संघट्टनं ब्रह्मणि हृदयांतः संचरणं जीवे तु अणौ सुखणम्। ये जीवे ये हृदयांत संचरणं जीवे तु अणौ सुखटम्। ये तद् भागवते वर्तते। ऋषिवर्तमसु ऋषिः जीवः वर्तमानि वर्तमा नाड्यः उदरमुपासते यऋषि वर्तमसु पूर्वदृशः परिसरपद्धतिं हृदयमारुणयोदहरं तत उदगादनं तव धामशिरः परमं पुनरिह यत् समेत्य न पतन्ति कृतान्तमुखे। न पतन्ति कृतान्तमुखे। हृदयान्तः संचरणं जीवेतु अणौ। जीवः भवति ऋषिः। ऋषि जीवः तस्य वर्तमा नाड्यः। अणौ जीवे सुघटं तथैव बहुधा जायमानत्वम् अपि। यद्यपि ऐच्छिक विग्रह परिग्रहेण तदुपाधिकं जायमानत्वं ब्रह्मण्यपि कथञ्चित् सम्पादयितुं शक्यं तथापि बहुधा जायमान इति यत्र लक्षणहेतोः क्रियायाः इति प्रथमा असमानाधिकरण शानच् विधायक सूत्रानुसारेण यो जायते सो अन्तः संचरति इत्यन्तः संचरण क्रिया लक्षणत्वेन उपन्यस्तं जननं प्रसिद्धतरं जीवगतमेव ग्राह्यम्। ये प्रायशः परमेश्वरस्य ईश्वर विषयकम् एव पुरुष सूक्त श्रुतिः मंत्रः सर्वैः उदाहर्यते। अन्तरजायमानो बहुधा विजायते। किन्तु वस्तुतः अजायमानो बहुधा विजायते। तत्र अजायमानः इति श्रुति इति भागः ईश्वरम् उद्दिश्य प्रोक्तं, पुरुषम् उद्दिश्य प्रोक्तं, बहुधा विजायते इति श्रुतिः कं जीवम् उद्दिश्य प्रोक्तम्। तस्मादनन्तरमन्त्रश्रुतिहृदयानन्द अंतः संचरण बहुधा जायमानत्व लिंगबलेन। जीवस्य अंतः संचरणम और लिंगबलत्वम अंद तत्र बहुधा जायमानत्व लक्षणम और हृदय अंतः नाड़ी वर्तमसु संचरण इत्यादि लिंगेभ्यः पूर्वापर संदर्भ सन्निधापित जीव विषय मंत्रांतर्गत शब्दार्थ प्रत्यभिज्ञान भूयस्त्वबलेन च मंत्रोपक्रमगत श्रुति समर्पितम् अपि एकं द्युभुवादि आधारत्वलिंगम बाध्यम इति तदौपचारिकं नेतव्यम् इत्याशंका निराकरणार्थं सूत्रं प्रकरणात् च। शंका कुतस्मादागता? श्रुति हृदयांत यदि जीवस्य हृदयांतः संचरणम् और बहुधा जायमानत्व लिंगबलेन पूर्वापर संदर्भ सन्निधापित जीव विषय मंत्रांतर्गत शब्दार्थ प्रत्यभिज्ञानः ज्ञानं वर्तते इत्यस्य बलीयांस्त्वं वर्तते। श्रुत्यर्थस्य बलीयांस्त्वं जीवपक्षे वर्तते। मंत्रोपक्रमस्तु श्रुति समर्पित यद्यपि साधारणतया ईश्वरे वर्तते। पुरुषे पुरुषः अंतरजायमानो बहुधा विजायते। तत्र पुरुषम् अपेक्ष श्रुतिः प्रवीति इति जनैः साधारणतया यं विधो अर्थः स्वीक्रियते। किन्तु श्रुति समर्पितम् अपि एकं द्युभुवाधारत्वलिंगं बाध्यम् इति तदौपचारिकं नीतव्यम् इत्याशंका निराकरणार्थं द्वितीयं सूत्रं प्रवृत्तं प्रकरणात् च। प्रकरणमिदं माण्डुकोपनिषदि कस्मिन् भगवो विज्ञाते सर्वं विज्ञातं भवति इति उपक्रमम् आरभ्य आसमाप्ति बहुतरश्रुतिलिंगादि नियमितं भूतयोनेरक्षरस्य परब्रह्मणः प्रकरणात्। ये प्रकरणं मुण्डकोपनिषत् प्रकरणम् अत्र वर्तते। मुण्डकोपनिषदि यत् प्रकरणं वर्तते तं यस्मिन् ब्रह्मसूत्रेषु कः मन्त्रः कस्य उपनिषदः मन्त्रः अत्र प्रासङ्गिकः तत्र कस्य अस्मिन् प्रकरणमिदं मुण्डको प्रकरणाच्च। प्रकरणं कुतस्मादागच्छति? मुण्डकोपनिषत् इत्यस्मात्। कस्मिन् भगवो विज्ञातः सर्वमिदं विज्ञातं भवति इति उपक्रम्य
बहुतरश्रुतिलिङ्गादि नियमितं भूतयोनैरक्षरस्य परब्रह्मणः तदेतददृश्यत्वादि गुणकः इत्यादिकरणस्य एव विरस्थापितम्। तथा च प्राकरणिकपूर्वापरमन्त्रगता गतानि ब्रह्मविषयाणि बहूनि श्रुतिलिङ्गानि समनन्तरमन्त्रगतलिङ्गद्वयापेक्षया बलवन्ति बलीयान् सह भवन्ति बलवन्ति। तेजलिङ्गे हृदयेषु रूपवती अजायमानो बहुधा विजायत इति श्रुत्यन्तरप्रसिद्ध ऐच्छिकविग्रह परिग्रहरूप बहुविध जननवती। ये ऐच्छिक विग्रह अत्र इंद्रो माया भी पुरुरूप जायते इत्यादिवत् तस्य ऐच्छिक विग्रह परिग्रह एव बहुधा विजायते इत्यस्य अर्थः कैश्चित् क्रियते। परब्रह्मणि परं शिवे अपि उपपद्येते। प्राकरणिक शब्द प्रकृत ज्ञान परामर्शितायाः समर्थितत्वात् सेतुपदे च तदनुसारेणैव प्रापकत्वलक्षणायाः वक्तव्यत्वात् च। तो अस्य प्राकरणिक प्रकरणात् च इत्यस्य न प्राणभृत् जीवश्च अनुपपत्तेः पुरा अनुपपत्ते प्राणभृत् न प्राणभृत् जीवश्च प्राणभृत् प्राणः जीवश्च न भवति और अतैव न भवति अद्वितीयः प्रधानम् अपि अचेतनं प्रधानम् अपि सर्वाधारः द्युभुवादि आयतनम् और द्युभुवादि आयतनं न भवति और सर्वोपादानत्वं प्रधानस्य न भवति इति एतावता मीमांसा। अत्र अधिकरणे बहिरंगापि एकवाक्यत्वयोग्य शब्दान्तरानुसारिणी एव लक्षणाग्राह्या इति व्यवस्थापितत्वात्। भाष्ये आत्मशब्दात् इत्यनेन एते सर्वेपि अतत् शब्दात् इति सौत्रपदार्थस्य पदार्थत्वे नोपलक्ष्यते। आत्मशब्दात् तो आत्मशब्दात् जीवपक्षम् आत्मशब्दात् ये क्वलिखितं भाष्ये अतः स्वतः परमेश्वरी एव द्युवाद्याचार आत्मशब्दात् इति कथमैतद्वायो सम्भवति भाष्ये न लिखितं। प्रकरणात् इत्यस्य भाष्यं न प्राणभत् जीवश्च अनुपपत्तेः। अच्छा, प्रकरणात् न प्राणभृत् जीवपक्षं दूषयति प्राणभृत् जीवः प्राणधारी प्राणभृत् जीवः। ये प्राणः जीवः प्राणग्रन्थिस्थः वर्तते अतएव प्राणभृत्। अनुपपत्तेरिति अणौजीवे मुख्यस्य द्युभुवाद्याधारत्वस्य इतरपरित्यागेन ज्ञेयत्वस्य इतरपरित्यागेन तद्ज्ञानाद् अमृतप्राप्तेर्द्युभुवाधारत्वोपयोगितया द्युभुवाधारत्वम् इत्यस्य आधारत्वेन कः लाभः व्याप्त्यर्थस्य आत्मशब्दस्य च अनुपपत्तेः इत्यर्थः। अनेन एते जीवपक्षे अपि अतत् शब्दाः इत्युक्तं भवति। अतत् शब्दात् इति अभक्षवद् अवधारणगर्भः समासः। अभक्षः तथा च तद्व्यतिरिक्तस्यैव प्रतिपादकात् तस्मिन् उपपन्नात् शब्दात् इति तस्य अर्थ इत्यभिप्रेत्य लब्धार्थो अनुपपत्तेः इत्यनेन दर्शितः स्यादेतत्। एषोणुरात्मा इति अग्रिममन्त्रप्रदर्शित जीव विषय मनप्राणाधारत्व प्रत्यभिज्ञानादि द्युभुवादि आधारो जीवः प्रतीयते न च तत्रात्म शब्दानुपपत्तिः। प्रणवो धनुषरो ह्यात्मा ब्रह्मतल्लक्ष्यमुच्यते अप्रमत्तेन वेत्तव्यं करवत्तन्मयो भवेत् इत्यस्मिन् मन्त्रे आत्मशब्दस्य प्रयुक्ततया तत्रापि तस्य तादर्थस्यैव युक्तत्वात्। न च तद्ज्ञानाद् अमृतत्वप्राप्तिः अनुपपत्तिशङ्का। तो तत्र यत्रोक्तं मुग्धोपसृप्य व्यपदेशात् च अस्मिन् सूत्रव्याख्याने तो तत्र जीवज्ञानादमृतत्वप्राप्तिर्न भवति। मनोमय प्राणशरीरनेता प्रतिष्ठितोऽन्ये हृदयं सन्निधाय
तद्विज्ञानेन परिपश्यन्ति धीरा आनन्दरूपम् अमृतं यद्विभाति इति अस्मिन् मन्त्रे तद्विज्ञानस्य ब्रह्मदर्शनहेतुत्वोक्त्या तद्वारा प्राप्तिहेतुत्वोपपत्तेः। तत्र बहवः वेदान्तप्रक्रियाणाम् अत्र यदि पूर्वज्ञानं स्यात् चेत् अवच्छेदवादः, आभासवादः, प्रतिबिम्बवादः, सृष्टिदृष्टिवादः, दृष्टिसृष्टिवाद और मुख्य एक जीववादः, दृष्टिसृष्टिवादः, सृष्टिदृष्टिवादः, दृष्टिसृष्टिवादः, अजातवादः। तत्र प्रथमे जीवज्ञानेन एव जीवज्ञानं विना जीवज्ञानं विना यथा प्रतिबिम्बज्ञानं विना बिम्बस्य ज्ञानं न भवति तद्विज्ञानेन परिपश्यन्ति तत्र मनोमय प्राणशरीरनीता प्रतिष्ठितोऽन्ये हृदयं सन्निधाय तत्र आत्मशब्दस्य किं जीव विषये प्रयुक्तत्वात् तत्र तद्विज्ञानेन परिपश्यन्ति धीरा। क्वचित् औपनिषदि यत्र आगमिकानां मते तु जीवेन आत्मना प्राविशानि तत्र जीवस्य आत्मत्वम् अविवर्तते न वा अन्यत्र वर्तते जीवात्मा में शुद्ध्यन्तान् ज्योतिरहं विरजाय पापा भूयासं जीव विषयेपि तत्र जीव इति उक्ते नामेकदेशग्रहणे नामग्रहणं जीव इति उक्ते सति जीवात्मा इत्यस्य ग्रहणं भवति। तो जीवेपि आत्मा आत्मतत्त्वस्य ग्रहणं स्यात् चेत् तो तत्र तद्विज्ञाने तत्र उक्तयः श्रुतिमन्त्राः श्रुतयः उदाहर्यन्ते जीवस्य अज्ञानात् तद्ज्ञानात् जीवज्ञानात् अमृतत्वप्राप्तिः न भवति इति न वक्तव्यं। क्वचित् तत्ज्ञानात् जीवज्ञानं जीव एव आत्मशब्देन मंत्रादिषु नैकेषु मंत्रेषु निर्दिष्टः। अतएव जीवज्ञानेन आत्मज्ञानं भवत्येव। तो अत्र उच्यते आयम्य तत्तद्भावगतेन चेतसा लक्ष्यं तवे तदेवाक्षरं सौम्य वित्ति। ये धनुर्गृहीत्वोपनिषदं महास्त्रं शरं युपासा निशितं संदधीत आयम्य तदभावगतेन चेतसा लक्ष्यं तदेवाक्षर सौम्य विद्या इति व्यवहित पूर्वमन्त्रे च पूर्वमन्त्रं किं धनुर्गृहीत्वोपन आत्मा प्रणवो धनुषरो हि आत्मा ब्रह्म तल्लक्ष्यमुच्यते अप्रमत्तेन भेत्तव्यं भेदव्यं शरवत्तन्मयो भवेत्। तदे तन्मयता जीवस्य उपासनया देहादि विवेकदार्ढ्यापादनेन तनूकरणश्च उक्तनीकरणोक्तेश्च जीवभावम् आसाद्य देहतादात्म्यं शिथिलं भवति न वा। तादात्म्ये भवति पशुत्वं। सर्वेपि पशवः अहं पशुवत् तत्त्वज्ञानं भवति। गौडः कृष्णः करवः प्रांशुः पीवरः परीतः इत्यादि विवेकः देहतादात्म्यम् उद्दिश्य एवंविधः प्रत्ययः भवति। ततोपि श्रेष्ठा भवन्ति जीवतादात्म्यापन्नाः जीवे आत्मनः किं भवति आत्मा जजानन मरिष्यति नैधतेषु जीवधर्माणां व्यावर्धनेन आत्मतादात्म्येन आत्मनि तादात्म्यापन्नः जीवधर्मात् प्रोच्यते। जीवधर्मेभ्यः परिचिन्नत्वादिधर्मेभ्यः न बाधते। तो जीवस्योपासनया देहादिविवेकदार्ढ्यापादनेन तनूकरणोक्तेश्च जीव इति जीवस्य उपासना फलितार्थ। एवं पूर्वमन्त्रगत शब्दार्थ प्रत्यभिज्ञानबलात् जीवो मंत्र प्रतिपाद्यः इति निश्चिते तत्रैव द्यो भू आदि आधारत्वं नेतव्यं न च अनेक मंत्र परामर्श सापेक्ष शब्दार्थ प्रत्यभिज्ञानो प्रतिभिज्ञा अनुसारेण उपक्रमगत सप्तमी श्रुति प्राप्तं। सप्तमी श्रुति को वर्तते सप्तमी श्रुति प्राप्तं लिंगम अन्यथा नेतुम अयुक्तम इति न शंक्यम। सत्यसंकल्पे मुक्तजीवे स्वसंकल्पवशेन मुख्यस्यापि दिघोआधारत्वस्य उपपत्तेः इत्याशंका निराकरणार्थं सूत्रं भेदव्यपदेशात्।
अत्र भेदव्यपदेशात् जीवेश्वरयो भेदस्य व्यपदेशात् ये भेदव्यपदेशात् च अत्र ईश्वरजीवाद् भेदो व्यपदिश्यते। समाने वृक्षे पुरुषो निमग्नो निशया शोचति मुह्यमानः जुष्टं यदा पश्यति मन्यमीशं महिमानमीतम् ईशम् अस्य महिमानम् इति वीतशोकः इति अतः स्वतः परमेश्वर एव दिभुवाधारः। ये किमर्थम् अत्र प्रस्तुतम्? जीवेश्वरयो भेदः कथम्? तत्र समाने वृक्षे अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यति मन्यमीशम् अस्य महिमानम् इति वीतशोकः। तत्र मुह्यमानस्य शोकमग्नस्य अनीशया निमग्नस्य जीवस्य पुरुषः अत्र जीवविवेक्षया जीवः तन्न भवति। जीव द्युभुवादि आधारत्वं जीवस्य न भवति और सर्व उपादानत्वं जीवस्य न भवति। तर्हि कस्य भवति? परमेश्वरस्य। तत् एव इति सावधारणेन एव इति अन्येषां अन्येषां निवृत्तिपूर्वकम् अन्येषां व्यावर्धनपूर्वकम् अतः स्वतः परमेश्वर एव द्युभुवादि आधारः। तत्र द्युभुवाद् आधारः स्वतः भवति। जीव ईश्वर जीव अथवा परब्रह्म जीव महत् जीव प्रधान इत्यादि द्वारेण अपि परमेश्वरस्य न भवति, किन्तु साक्षात् एव भवति। स्वतः परमेश्वर एव द्युभुवा धारः प्रकरणात्। तत्र प्रकरणम् अत्र किं भवति? प्रकरणम् अत्र प्रकरणात् इति उक्ते मुण्डकश्रुतिः आसीत्। प्रकरणं प्रकरणात् च प्रकरणात् अत्र प्रकरणम् आसीत्। प्रकरणम् अथ परायया तदक्षरमधिगम्यते इति परस्य खलुविदं प्रकरणम्। द्वे विद्ये वेदितव्ये परा च अथ परायया तदक्षरमधिगम्यते इति परस्य खलुविदं प्रकरणम्। अतश्च परमेश्वरः पराविद्यया यया पराविद्यया परमेश्वरः अधिगम्यते अक्षरः परमेश्वरः अधिगम्यते तस्याः अत्र प्रसङ्गः प्रकरणाच्च स्थित्यदनाभ्याम् इति अस्य सूत्रस्य विचारः श्वः भविष्यति। इदानीं निरुपद्रवस्य बॉबी भट्टी। प्रणम्यन्ते स्वामिचूर्ण। हाँ जी, नारायण। क्या अस्माभिः किम् अधीतम्? शक्तिलहरी सादृश्यं। हाँ, परमेश्वरस्य निस्तरङ्गत्वं प्रकाशात्मकत्वम् और भगवत्याः किं भवति? क्षेपसम्प्रकटनग्रहोन्मुखी सा त्वं बलहरी शिवाम्बुधेः क्षेपसम्प्रकटनग्रहोन्मुखी मृगेन्द्रागमस्य यस्योन्मेषनिमेषाभ्यां जगतप्रलयोदयौ इत्यादि मंत्रस्य उदाहरणपूर्वकं भगवत्याः परम कारुणिकायाः अनुग्रहेकप्रयोजनवत्याः शिशिक्षोन्मेषादि पंचकृत्येषु प्रवृत्तिर्भवति। स्वतः शिवस्य निस्तरङ्गत्वात् स्वात्मनैव प्रवृत्तिर्न भवति इति अपि भङ्ग्या सिद्धान्तितम्। इदानीं निरुपद्रवस्य बृहतश्चैव विषयोन्मुखत्वं सफलम् इति ब्रुवन् शत्रुसत्त्वे सुखोपगमो दुःशक इति सिद्धान्तयन् शक्तेः निदान चिदानन्दमयत्वं प्रतिपादयति। निरुपद्रवः तत्र उपद्रवादि संकोचाः यत्र न सन्ति बृहतश्च यत्र देशतः कालतः वस्तुतः संकोचत्वं न भवति विषयोन्मुखत्वं सफलं भवति। निरुपद्रवस्य विषयोन्मुखत्वं सफलं बृहतश्च नित्यब्रह्मणशीलस्यैव विषयोन्मुखत्वं सफलम् इति ब्रुवन् शत्रुसत्त्वे सुख उपगमः दुःशकः। शत्रुसत्त्वे तत्र उभयोः विरोधे तुल्यबलविरोधे सुखेन उपगमः
दुःशका अर्थात दुःखेन सुखोपगमः भवति सुखतया उपगमः भवति इति सिद्धान्तयन् शक्तेः चिदानन्दमयत्वं प्रतिपादयति। यः परो निरुपसर्गतः परः यः परो निरुपसर्गतः परः स्यान्महान् अपि च केवलः शिवे स्यान्महान्नपि च केवलः शिवे उत्तरं च विषयोत्सवस्तदा उत्तरं च विषयोत्सवस्तदा आनन्द उल्लसति चिद्घना यत् आनन्द उल्लसति चित्खनासि यत्। हे शिवे यः परो निरुपसर्गतः परः स्यान् महाप्नपि च केवलः उत्तरः स एव विषयोत्सवः आनन्दम् उल्लसति। यदा कस्मैचित् गले पाशं दत्वा कश्चित् राजेन दण्डितः राज्ञा दण्डितः गले पाशं दत्वा श्वः म्रियमाणः निगृह्यमाणः कश्चित् जनः स तस्मै यदि इदानीं किमपि सच्चन्दनवनितादि बहुविधाः सुखोपभोगसामग्री तस्मै समर्प्यते स तु किं मोदमानः स्यात्? नहीं मृत्युभीत्या और संकोचभीत्या किमपि तत् विषेन्द्रियजन्य तत्र विषयोपभोगे समर्थः न भविष्यति। यः यो भूमा तत्सुखं यदल्पं तन्मर्त्यं यदल्पम् ईषत् अपि न्यूनत्वे सति तस्य मर्त्यत्वं भवति। तो निरुपसर्गतः यः परः परमानन्दः यः स्यान् महत् तस्मिन् महत्ता स्यात् और निरुपद्रवः अर्थात् तस्मिन् कश्चित् विषयेन्द्रिय सन्निकर्षी व्यवच्छेदकत्वं यत्र न स्यात् तस्यैव तत्रैव विषयोत्सवः भवति। किञ्चित् किञ्चित् यथा किं वर्तते निजानन्दलवीभूत स्वात्मानन्द ब्रह्मादि आनंद संतति एक मनुष्याणाम् आनन्दम् आरभ्य प्रजापति आनंदम् इंद्रस्य आनंदम् प्रजापतेरानन्दम् तत् सर्वं स्वात्मानन्दलवीभूत स्वात्मानन्दस्य कणिका मात्रं तत् सर्वेषां मनुष्यम् आरभ्य प्रजापतिपर्यन्तानाम् आनन्दः आनन्दस्य आनन्दम् उपजीवयन्। तो यद्यत् आनंद तर्हि प्रोक्तं श्रोत्रस्य च कामः तस्य यः श्रोत्रियः स श्रुतिबलात् अकामहतः प्रणहितविरहदैषणावन्तः तत्तत् स साक्षात् परमानन्दं प्राप्नुवन्। येषाम् उच्चावचत्वं किञ्चित्कत्वं कदाचित्कत्वम् और न्यूनातिरेकः यत्र भवति आनन्दे तद्भवति केवलम् आनन्दाभासमात्रम्। उत्तरं च विषयोत्सवस्तदा विषयोत्सवः तदा आनन्दं भवति। तत् कथं भवति चिद्घनासि यत् यतो हि भवति साक्षात् चिद्घना चिद्घनरूपिणी अतएव आनन्दस्य यत् आनन्दे न्यूनातिरेकः क्वचित् कत्वं कादाचित् कत्वं यत्किमपि भवति तादृशे आनन्दे सुखं नास्ति। केवलं भगवत्या एव स्वात्मानन्दस्य एव तावत् भवति परमानन्दत्वं तं प्राप्य एव विषयोत्सवः अपि तं प्राप्य एव भवति। ध्रियते यावदेकोऽपि रिपुस्तावत् कुतः सुखं। ये रिपुस्थानीयः ये अत्र उक्तं शत्रुसत्त्वे सुखोपगमो दुःशकः। यदि सर्वे तत्र द्वन्द्वे सति यदि सम्पूर्णं सच्चन्दनवनितादि सम्पूर्णं प्राप्तं किन्तु एकः व्यवधायकः ये अस्य अधिकं स्यात्। ये प्रहसनिका वर्तते कस्यचित् द्वयोः एकस्य प्रतिवेश्यः शिवम् आराधितवान् स कथयति यत् शिवेन पृष्टः किमिच्छति तत् अहं विचार्य वदामि तो तदास्तु इति कृत्वा शिवः किन्तु शिवः कथयति तव प्रातिवेश्यः द्विगुणितं प्राप्स्यति। तेन किं प्राप्तं किं प्रार्थितं मो चक्षुः स्फुटितं स्युः मो चक्षुः स्फुट्येत तत्प्रतिवेश्यस्य उभौ चक्षुंसि स्फुटिते स्फुटितानिव द्वे उभयोः
द्वे चक्षुंषि स्फुरितानि प्रातिवेश्यस्य। तो एवं एकेपि शत्रुः एकस्यापि शत्रुत्वे सम्पूर्णं तस्य यत्किमपि सुखं भवति तन्मोघः भवति। माघस्य उक्ति यत्र वत् धृते यावदेकोऽपि रिपुस्तावत् कुतः सुखम्। उच्छिन्न सरवारातिरेकोऽपि आत्मवत्तया दृढनिश्चयवत्तया विशालो भवेदेव। एकाकित्वम् असहाये प्रयुज्यते, असहायत्वं तु परस्परातिरिक्त सहायभावेन द्वयोर्बहूनामपि भवति, किन्तु केवलं प्रयतात्मवत्तया न वाच्यतामर्हति। एवं प्राप्तात्मबलात् केवल एकलोऽपि महासहाय इति महति कार्ये प्रभवति। उत्तरमन्तरं विषयोत्सवो गृहमेदित्वा प्रयुक्त भोगरसाभिस्पृहा जायते चेत आनंद उल्लसति। असपतनो असपतनम असपत्नमृत्थम असपतनः भवति वस्तुतः सुखी। तो एगे भी ये शत्रु ये टीकाकारेण अत्र प्रयुक्तं माघोक्तिः यत्र सुखोपगमो शत्रुसत्त्वे सुखोपगमो दुःशका। इह चिन्निरन्तरं कदापि आनन्दव्यतिरिक्ता क्षणमप्यवतिष्ठेत वस्तुस्वाभाव्या निरुपप्लवा केवला एकापि चित्त स्वभावतया महती स्यादेव। यस्मात् कारणत्वं चिता घना निबिडा निरन्तरा त्वमसि तस्मात् त्वयि आनन्दोल्लास व्यतिरेक संभावना एव नास्ति। स्वात्मानन्दलवीभूत ब्रह्माद्यानन्द संततिः इति नाम अस्य व्याख्याने स्वात्मानंद अत्र स्वात्मानंद इति स्वात्मानंद एव। श्रोत्रियस्य अकामहतस्य यः आनंद स्वात्मानंदार्थात् स्वात्मा भेदेन ब्रह्मणः अभ्युपगमजन्यं यद निरवधिकम् आनंदं भवति। यद्वा देव्याः यद आनंदं, देवी स्वतः चिदानंद घना और तत्र आनंदे न्यूनातिरेकः न भवति। तत्र व्यतिरेक सद्वितीयत्वं किंचित्कत्वं कादाचित्कत्वं तत्र न संभवति भगवत्याम्। अतएव यथा निरुपाधिकः केवलो महान् तथैव निरुपाधिका छिन्न महती आनंद घना एव स्थीयते तयोर अयुत सिद्धिवृत्तित्वात्। चिद आनंदयो अयुत सिद्धिवृत्तिः कस्य चैतन्यस्य और आनंद रूपस्य आनंद घनत्वात्। एतेन शिवशक्ति शक्तिशिवयोर्यामलत्वं नैसर्गिकम्। तत्र अन्यतरसद्भाव संभावनेन शैविषाक्त संवृतायै असंभाव्य चिदानंद घनायां त्वयि विषय भोगोपि मोक्षायत। तत्र चिदानंद घनत्वात् भगवत्या बहिर्भूतं विषय भोगापि मोक्षायते। गेहम नागति गर्वितः प्रणमति स्त्री संगमः मोक्षते। मृत्युर्वैद्यति पातकी सुकृतते क्ष्मावल्लभो दासति। यब्रे किं वर्तते? मृत्युर्वैद्यति पातकी सुकृतति क्ष्मावल्लभो दासति। एका पंक्ति न स्फुरति। गेहम नागति गर्वित प्रणमति स्त्री संगमः मोक्षति। गर्वित प्रणव उस दूषणं गुणति किमसि दूषणं गुणति मृत्युर्वैद्यति दूषणं गुणति वैद्यति दूषणं गुणयति गुणति गुणयति क्ष्मावल्लभो दासति। दासति। हाँ अग्रे किंस्ति पापन्दे भवभीति भंजन करीं गौरीं प्रपदि सप्रियान् चिदानंद घनायां त्वयि विषय भोगोपि मोक्षायत। प्रोक्त प्राप्तोक्त विषय विध सामर्थ्यस्य भोग पुरुषार्थापि भोग पुरुषार्थता अपि अनेन पद्येन संकेत्यते। यदि जनैः साधारण चतुर्विध पुरुषार्थ सिद्ध्यर्थम् अमुकं सूत्रं पठिष्ये इति वचोभिः एव उच्चार्यते, किन्तु चतुर्विध पुरुषार्थानां संप्राप्तौ येषाम् अन्योन्यभावः कथं स्यादिति कैश्चित् न ज्ञायते। तत् केवलं शाक्तागमेषु एव ये अस्यापि अयमेव अर्थः। वामे नारीरमणकुशला दक्षिणे मध्यभाण्डं। तत्र वामे कामपुरुषार्थः, दक्षिणे मध्यम अर्थपुरुषार्थः, पृष्ठे भवति धर्मपुरुषार्थः, अग्रे भवति मोक्षपुरुषार्थः।
एवं पुरुषार्थचतुष्टयानां शरीरस्य पुरतः परितः भावना क्रियते शाक्तैः। अथेदानीं निरंशसांशभेदेन भगवत्याः स्वरूपत्वम्। अच्छा, 32तमे श्लोके भगवत्याः चतुर्विध पुरुषार्थ प्रदत्तम् अपि भङ्ग्या सूच्यते, चण्ड्याम् अपि वर्तते। ये चण्ड्यां ये जानन्ति इदानीं सन्ति किम्? दिवाकर जी, देवी देवी भक्तं भजेत् जनम। जी देवी भक्तं भजेत् जन प्राधानिके रहस्य मूर्ति रहस्य वा वर्तते। इदानीं न स्मर्यते। देवी भक्तं भजेत् जनम, नारी भूत्वा योषिदादिवत् देवी साक्षात् पत्नीवत् जनम भक्तं भजति, तस्य शुश्रूषा इत्यादिकं करोति। जी तत्कृते भोगान् सम्पादयति। भोगपुरुषार्थता अपि अनेन पद्येन सङ्कीर्त्यते। अथ इदानीं निरंशसांशभेदेन भगवत्याः स्वरूपद्वयं संसूचयन् सृष्टिकाडी स्वरूपं च सूचयन् मातरं स्तौति। विश्वसंहृतिपदे लयोज्जिते विश्वसंहृतिपदे लयोज्जिते ईयसे यदि निरंशतः शिवे लीयसे यदि निरंशतः शिवे सृष्टिकार्यस्य या वही पदे सृष्टिकाल्यस्य या वही पदे उत्तमं जगदाशु गृह्यते। क्षिप्तमम्ब जगदासु गृह्यते। बही पदे क्षिप्तं जगद आशु गृह्यते। विश्वसंहृतिपदे लये यः विश्वम्, अत्र विश्वम् इति पदेन षडध्वात्मकं विश्वं यद्वा प्रकाशविमर्शात्मकं विश्वम् अथवा षट्त्रिंशत् तत्त्वात्मकं विश्वं यदानीं संह्रियते तस्मिन् पदे यदानीं स्वस्मिन् तत्र कारणे कारणावस्थायां लये विश्वं यदानीं परित्यज्यते यदि निरंशतः लीयसे तदानीं बहिपदे क्षिप्तम् अम्ब जगदाशु गृह्यते। बहिपदे क्षिप्तं सुशिक्षोन्मेषे जाते तदानीं भवत्याः अविधानं सृष्टिकाली इति भवति। शोभनम्। जी स्वामी जी। प्रकाश विमर्श स्वभावे यदि लयेन मुख्यलयेन उज्यते परित्यप्ते विश्वसंहृति पदे विश्वस्य अवान्तर संहार पदे स्थाने निरंशतः आपेक्षिक पूर्णता लीयसे लयं प्राप्नोसि। ये आपेक्षित पूर्णता किम? बीजावस्थापन प्रविलापन तस्थानि तथापि तद्वद पंचकृत्यानि करोति। चतुर्थं कृत्यं बीजावस्थापनम्। बीजावस्थापने यदानीं भावि संस्थिति इत्यस्य कृते कश्चित् बीजम् अवस्थापयति, पृथक्तया स्थापयति और संप्राप्ते तस्य तेषां बीजानां वपनादिभिः पुनः तस्य शस्यादि निमित्तं बीजानां निर्वपनं क्रियते। एवमेव बीजावस्थापन प्रविलापनं भर्जितं बीजानां भावि संस्थिति बीजानां भर्जनं भवति। तो प्रविलापनतस्थानि प्रविलापनम् अंशेन मुख्यलये बीजावस्थापनावस्थायां विश्वसंहृतिपदे विश्वस्य अवान्तरसंहारपदे आपेक्षिक पूर्णतायाः लीयसे लयं प्राप्नोसि। बहिपदे स्वीय हृदय देशात् अपरपार्श्वे बाह्यस्थाने क्षिप्तं जगदाशु गृह्यते। बहिपदे अर्थात स्वस्मिन् स्वात्मस्वभित्तौ इति उक्त्या स्वस्मिन् बहि अंतर्बहि भेद विभागः तत्र नास्ति। बहि नाम स्व चिदाकारात् बहिर्भूतम्। यथा मुकुरनगरवत् दर्पणं यथा दर्पणस्य अभ्यन्तरे स्थितः अपि दर्पणात् बहिराभाति एवमेव बाह्यस्थाने क्षिप्तं जगत् आशु गृह्यते। अर्थात् जगतः तत्र ग्रहणं भवति। स्फुरत्तावादे जगतः एकवत् तत्र प्रसैवकात् किं भवति अक्षोटादि अक्षोटादि निर्गमनवत् भवति जगतः। यदो अस्य कदम्बकोरकन्यायेन जगतः
भवति क्षेपपदे जगतः तत् किं भवति सृष्टिर्भवति इदानीं तडिदित्यादि ध्वनिना इदानीं विद्युत् मेघगर्जनं भवति तदानीं स्वयमेव कदम्बकोरकाः उत्पन्नाः भवन्ति यस्य नाम कदम्बकोरकं कदम्बकोरकन्यायः कदम्बकोरकन्यायेन सशिक्षा उन्मेष समकालिकम् एव षट्त्रिंशत्तत्त्वात्मकं विश्वं बहिःपदे बाह्यस्थाने क्षिप्तं तद्भवति स्वस्य स्वातन्त्र्यस्य बलेन अत्र स्वातन्त्र्यबलम् एव अत्र दार्ष्टान्ते स्वातन्त्र्यबलम् और दृष्टान्ते विद्युद्गर्जनं मेघगर्जनं बहिष्कृतं जगद अनायासेन शीघ्रं गृहीत्वा लयाय ददासि अर्थात् लयं करोषि तत्र सृष्टिकाले कलयित्री सृष्टिकाले उत्पन्नस्य जगतः जगदीं व्याप्य एव तस्य संहारः भवति तर्हि सृष्टेः कलयित्री भक्षिका अस्ति सर्वापि सृष्टिर्लयो वा अंशतः एव कल्प्यते सृष्टिः लयः वा अंशतः कल्प्यते नो चेत् यदि एकान्ततः सृष्टिः तत्र मीमांसकादिवत् न कदाचित् अनीदृशं जगत् इति स्थितिः स्यात् तर्हि लय एव न भविष्यति और यदि संहारः तर्हि येषु इव संहारपक्षे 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 जगतः एकान्ततः इदानीं संहारः बाधः स्यात् ततः पुनः सृष्टिबीजस्य तत्र किं सम्भवः न भविष्यति अत एव शिवस्य शक्तिर्वा साङ्गपरिवार उभयकर्मणि व्यापृतो भवति इति संकीर्तो अभिव्यक्तो वा उपलभ्यते निरंशप्रलये पूर्वोक्तस्य परिकरस्यापि कालोत्थिता महादेव सानन्दानन्दिनी शिवा चिद्घना युगमध्यस्था अक्षराक्षरगोचरा अकुला कलयन्नित्या कालकाली निराकुला सा कला नीयते यस्यां सृष्टिकाली सा स्मृता तो इतः अग्रे श्वः अध्यक्ष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दारुणरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्यविदायिने स्वात्म परमार्था भासी अच्छा जी